ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। नवमोऽध्यायः। निशुम्भवधः। ध्यानम्। ॐ बन्धूककाञ्चननिभं रुचिराक्षमालाम्। ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः। पाशाङ्कुशौ च वरदां निजबाहुदण्डैः। बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रं। बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रम्। अर्धाम्बिकेशमनिशं वपुराश्रयामि। अर्धाम्बिकेशमनिशं वपुराश्रयामि। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। नवमोऽध्यायः। निशुम्भवधः। ध्यानम्। ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः। बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रम्। अर्धाम्बिकेशमनिशं वपुराश्रयामि। ॐ राजोवाच। विचित्रमिदमाख्यातं भगवन् भवता मम। विचित्रमिदमाख्यातं भगवन् भवता मम। देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितं। देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितम्। ॐ राजोवाच। विचित्रमिदमाख्यातं भगवन् भवता मम। देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितं। भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते। भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते। चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः। चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः। भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते। चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः। ऋषिरुवाच। चकारकोपमतुलं रक्तबीजे निपातिते। चकारकोपमतुलं रक्तबीजे निपातिते। शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे। शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे। ऋषिरुवाच। चकारकोपमतुलं रक्तबीजे निपातिते। शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे। हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन्। हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन्। अभ्यधावन्निशुम्भोत्थ मुख्यया सुरसेनया। अभ्यधावन्निशुम्भोत्थ मुख्यया सुरसेनया। हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन्। अभ्यधावन्निशुम्भोत्थ मुख्यया सुरसेनया। तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः। तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः। सन्दष्टौष्टपुटा क्रुद्धा हन्तुं देवीमुपाययुः। सन्दष्टौष्टपुटा क्रुद्धा हन्तुं देवीमुपाययुः। तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः। सन्दष्टौष्टपुटा क्रुद्धा। हन्तुं देवीमुपाययुः। आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः। आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः। निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः। निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः। आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः। निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः। ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयोः। ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयोः। शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः। शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः। ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयोः। शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः। चिच्छेधास्तांश्चरांस्ताभ्यां चण्डिका स्वशरोत्करैः। चिच्छेधास्तांश्चरांस्ताभ्यां चण्डिका स्वशरोत्करैः। ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरो। ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरो। चिच्छेधास्तांश्चरांस्ताभ्यां चण्डिका स्वशरोत्करैः। ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरो। निशुम्भो निशितं खड्गं चर्म चादाय सुप्रभं। निशुम्भो निशितं खड्गं चर्म चादाय सुप्रभम्। अताडयन्मूर्ध्नि सिंहं देव्या वाहनमुत्तमम्। अताडयन्मूर्ध्नि सिंहं देव्या वाहनमुत्तमम्। निशुम्भो निशितं खड्गं चर्म चादाय सुप्रभम्। अताडयन्मूर्ध्नि सिंहं देव्या वाहनमुत्तमम्। ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम्। ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम्। निशुम्भस्याशु चिच्छेद चर्म चाप्यष्टचन्द्रकम्। निशुम्भस्याशु चिच्छेद चर्म चाप्यष्टचन्द्रकम्। ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम्। निशुम्भस्याशु चिच्छेद चर्म चाप्यष्टचन्द्रकम्। छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः। छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः। तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखाद्गताम्। तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखाद्गताम्। छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः। तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखाद्गताम्। कोपाध्मातो निशुम्भोऽथ शूलं जग्राह दानवः। कोपाध्मातो निशुम्भोऽथ शूलं जग्राह दानवः। आयातं मुष्टिपातेन देवी तच्छाप्यचूर्णयत्। आयातं मुष्टिपातेन देवी तच्छाप्यचूर्णयत्। कोपाध्मातो निशुम्भोऽथ शूलं जग्राह दानवः। आयातं मुष्टिपातेन देवी तच्छाप्यचूर्णयत्। आविध्यात गदां सोऽपि चिक्षेप चण्डिकां प्रति। आविध्यात गदां सोऽपि चिक्षेप चण्डिकां प्रति। सापि देव्या त्रिशूलेन भिन्ना भस्वत्ममागता। सापि देव्या त्रिशूलेन भिन्ना भस्वत्ममागता। आविध्यात गदां सोऽपि चिक्षेप चण्डिकां प्रति। सापि देव्या त्रिशूलेन भिन्ना भस्वत्ममागता। ततः परशुहस्तं तम् आयान्तं दैत्यपुङ्गवम्। ततः परशुहस्तं तम् आयान्तं दैत्यपुङ्गवम्। आहत्य देवी बाणौघैरपातयत भूतले। आहत्य देवी बाणौघैरपातयत भूतले। ततः परशुहस्तं तम् आयान्तं दैत्यपुङ्गवम्। आहत्य देवी बाणौघैरपातयत भूतले। तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे। तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे। भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकाम्। भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकाम्। तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे। भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकाम्। सरतस्तस्ततात्युच्चैः गृहीतपरमायुधैः। सरतस्तस्ततात्युच्चैः गृहीतपरमायुधैः। भुजैरष्टाभिरतुलैः व्याप्याशेषं बभौ नभः। भुजैरष्टाभिरतुलैः व्याप्याशेषं बभौ नभः। सरतस्तस्ततात्युच्चैः गृहीतपरमायुधैः। भुजैरष्टाभिरतुलैः व्याप्याशेषं बभौ नभः। तमायान्तं समालोक्य देवी शङ्खमवादयत्। तमायान्तं समालोक्य देवी शङ्खमवादयत्। ज्याशब्दं चापि धनुषः चकारातीव दुस्सहम्। ज्याशब्दं चापि धनुषः चकारातीव दुस्सहम्। तमायान्तं समालोक्य देवी शङ्खमवादयत्। ज्याशब्दं चापि धनुषः चकारातीव दुस्सहम्। पूरयामास ककुभो निजघण्टा स्वनेन च। पूरयामास ककुभो निजघण्टा स्वनेन च। समस्तदैत्यसैन्यानां तेजो वधविधायिना। समस्तदैत्यसैन्यानां तेजो वधविधायिना। पूरयामास ककुभो निजघण्टा स्वनेन च। समस्तदैत्यसैन्यानां तेजो वधविधायिना। ततः सिंहो महानादैः त्याजितेभमहामदैः। ततः सिंहो महानादैः त्याजितेभमहामदैः। पूरयामास गगनं गां तथैव दिशो दश। पूरयामास गगनं गां तथैव दिशो दश। ततः सिंहो महानादैः त्याजितेभमहामदैः। पूरयामास गगनं गां तथैव दिशो दश।